देहार्धधारिणं दिव्यसिंहासनासीनं दिव्यभोगसमन्वितं दिग्देवता समायुक्तं सुरासुरो नमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। ॐ शुक्ले यजुर्वेदीय रुद्राष्टाध्याये प्रथमोऽध्यायः। हरिः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निदेनां त्वा निदेपतिं हवामहे वसो मम अहमजाने गर्भधाम त्वमजासे गर्भधाम गायत्रे त्रिष्टवजागत्यो निष्टोपान्त्या स्वाहा बृहत्षणेहा काकप्सोचिभिः साम्यं कृत्वा द्विपादाजाश्चातुपादा स्त्रीपादाजाश्च खट्पादाः द्विछन्दाजाश्च स्वछन्दाः शुचिभिः साम्यं कृत्वा सहस्तोमाः सह छन्दसो आवृतः सह प्रमारेखायः सप्तदैत्याः उद्रेकां सन्धः मनोदृश्यते जाग्रतो घोरमवैति देवं तादोषपदास्य तथैवेति घोरान्तमं ज्योतिकां ज्योतिरेकं तन्मे शिवासङ्कल्पमस्तु येन कर्माण्यपसो माणिकिनो यज्ञे कृणवन्ते वेदथे खोदीयाः जातपर्वं यक्षमान्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत
चेतो हेतश्च ज्योतिरन्तरमृतं प्रजासो जस्मान्नरेते केचन कर्म केयते तन्मे मनः सेवासङ्कल्पमस्तु जेनेदं भूतं भुवनं भावेकपरिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः सेवासङ्कल्पमस्तु यस्मिन्नृचः सामजयोगुङ्के यस्मिन्प्रतिष्ठेता रथानाभावेवाराः यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः सेवासङ्कल्पमस्तु सुखारतेरश्वानेव जन्मानख्यान्यनीयते येष गर्भाजेन